श्री दत्तात्रेय कवच ब्रह्मवैवर्त पुराण श्री गणेशाय नमः ॐ द्रां दत्तात्रेयाय नमः अस्य श्री दत्तात्रेय कवच स्तोत्र महामन्त्रस्य अङ्गिरसो भगवान् ऋषिः श्री दत्तात्रेय परमात्मा देवता ऐं बीजं क्लीं शक्तिः स्वाहा कीलकं मम श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेत् संयमिसेवितां सेवितां ह्रीकमलं तत ततप्रकाश उज्ज्वलम् मायागूढविहारिणं यदि सदा महिष्मति पावनं रेवातीरविहारिणं यतिवरं भक्तार्तिनिर्वाहकं योगारुमतिं प्रसन्नवदनं योगीश्वरी भजे अथ कवचम् पूर्वस्यां दिशि योगीशः अग्नेयां दिशि माधवः दक्षिणे पातु सर्वात्मा नैरुत्यां भक्तवत्सलः प्रतीच्यां पातु ब्रह्मण्यो वायव्यां च दिगम्बरः उदिच्यां सुव्रतः पातु ईशान्ये पातु भद्रदः अधस्तात विष्णुभक्तस्तु सर्वतः पातु सर्वगः दत्तात्रेयः शिरः पातु ललाटं मौनिशेखरः भ्रुमध्यं पातु सर्वज्ञो नेत्रे पातु दयानिधिः नासां पातु महायोगी श्रुतिं पातु श्रुतिप्रियः स्कन्धो मनोजवः पातु पार्श्वे च पुरुषोत्तमः करयुग्मं च मे पातु कार्तवीर्यवरप्रदः नखान पातु अघसंहारी कुशो पातु भयापः नारायणात्मकः पातु वक्षसि स्तनयोस्तथा पृष्ठतः सर्वदा पातु सर्वलोकनियामकः उदरं च अच्युतः पातु नाभिं पातु महात्मकः अत्रिपुत्रः कटिं पातु सक्थिनिं पातु शाश्वतः गोह्यं च मे सदा पातु नग्नवेषधरः परः उरु पातु त्रिकालज्ञो जानुनिं पातु शङ्करः जङ्घे मायजितः पातु पातु गुल्फौ स्वयं प्रभुः पादौ पातु सदा भोगी सदा योगी कराङ्गुलिः त्रिकालज्ञो अखिलवपुः पातु रोमाणि सर्वगः ॐ नमो भगवते दत्तात्रेयाय सर्वलौकेकसनुत्ताय सर्वनियामकाय सर्वतन्त्राय सर्वकामफलप्रदाय सर्वविद्यां पारङ्गताय सर्वयोगीन्द्रमुनीन्द्रसेविताय सर्वभक्तलोकरक्षणाय सदा ब्रह्मचर्यव्रतधराय मायागूढविहाराय जडोन्मत्तः मुकबधीरस्वरूपाय नग्नवेशसञ्चाराय ॐ नमो भगवते दत्तात्रेयाय मुनिपतये सर्वदेवाभयप्रदाय सर्वराक्षसविनाशकारणाय सर्वोपद्रवनिवारणाय सर्वमन्त्रयन्त्रतन्त्रनिवारणाय सर्वग्रहोच्चाटनाय सर्वरोगविनाशनाय ॐ ह्रीं क्रों क्षौं क्रूं ह्रीं ह्रूं श्रीं ॐ नमो भगवते कार्तवीर्यसमुद्धरणाय रेवानदीजलक्रीडापरायणाय माहिष्मतीपूरनिवासाय अनुसूयागर्भसम्भुताय अत्रिनेत्रानन्दकराय क्षणमात्रलोकसञ्चरणाय शमदमयमनियमसम्पन्नाय ब्रह्मराक्षसभूतवेताळ पौशाचिकशाकिनि डाकिनि पूतनादिग्रहनिवारणाय आश्रितार्तिनिवारणाय संस्मरणमात्रसम्निहिताय श्रीदत्तात्रेयाय योगीश्वराय सर्वकार्याणि मे साधय साधय सर्वदा रक्ष रक्ष हुं फट् स्वाहा फलश्रुतिः दत्तात्रेयकवचं य इदं शृणुया नरः लिखे वा धारयेद्यस्तु पठेद्वा नियतः पुमान् सर्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत् राजद्वारे महाघोरे सङ्ग्रामे देशविप्लवे नदीसङ्क्रमणे चैव तथा चोरग्निसङ्कटे गजसिंहव्याघ्र शालावृकभिममहोरगः अरण्ये दस्यु सङ्कीर्णे पर्वते दुर्गमे तथा ब्रह्मराक्षसगन्धर्वभूतयक्षग्रहादिकहे शाकिनी डाकिनी यातु प्रेतेभ्यो न भयं भवेत् अपुत्रो लभते पुत्रान् निर्देह नो धनवान् भवेत् विद्यार्थी चाप्नुयाद्विद्यां मोक्षार्थी मोक्षमाप्नुयात् रोगी च मुच्यते रोगाद् बुद्धो मुचेत बन्धनात् अपस्मारक्षय व्याधि स्फोटिकान् विललास्तथा एकाहिकं द्वयाहिकं च ्राहिकं च चतुर्थकं पाक्षिकं मासिकं चैव ज्वरमस्ति गतं तथा शीतोष्णतापज्वरो वा दूरादेव विनश्यति सद्यः प्राप्तिं विवादे विजयप्रदं सर्वग्रहानुग्रहभाक् सर्वसम्पत्प्रदायकम् दत्तात्रेयप्रसादेन सर्वान् कामान् अवाप्नुया इति श्रीब्रह्मवैवर्तपुराणे श्रीदत्तकवचं सम्पूर्णम्